मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। चतुर्णां राज्यानां गणानुसारं पश्चिमबंग प्रदेशे भाजपेति दलम् आश्चर्यजनकतया ऐतिहासिकतया आधिक्यं सम्प्राप्य विजयं प्राप्तम्। तमिलनाडुराज्ये नूतनतया प्रविष्टस्य अभिनेतुः श्री जोसेफ विजयस्य तमिल्गा वेट्री कज़गम टीवीके इति दलं विजयं प्राप्य इतिहासं रचितम्। आसाम पुदुचेरी राज्ययोः अपि भाजपेति दलं विजयं सम्प्राप्तम्। केरलराज्ये कांग्रेस दलं नेतृत्वे यूडीएफ दलं विजयं प्राप्तम्। पश्चिम बंगाल राज्यस्य 93,200 विधानसभा आसनेषु आहत्य 61 निर्वाचन क्षेत्राणां परिणामाः घोषिताः। पश्चिम बंग आसाम पुदुचेरी राज्येषु भारतीय जनता पार्टी इति दलस्य विजयस्य अनन्तरं ह्यः सायंकाले कुंटी जनपदे उत्सवमयः वातावरणः दृष्टः। जनपदस्य विभिन्नेषु क्षेत्रेषु भाजपा कार्यकर्तारः समर्थकाः च आतिशबाजीं कृत्वा परस्परं मिष्टान्नं जालमोटी च भोजयित्वा हर्षं प्रकटितवन्तः। अस्मिन् समये तोरफा नगर भवनात् नृत्यगीतैः सह कार्यकर्तारः विजययात्रां निर्यातितवन्तः। या हिल चौकं मुख्यमार्गं च अतिक्रम्य करामोड पर्यन्तं गतवती। समग्रे मार्गे भाजपा समर्थकानाम् उत्साहः दृष्टः आसीत्। यो अस्मिन् अवसरे पूर्व विधायक कोचे मुंडा उक्तवान् यत् एषः विजयः प्रधानमन्त्रिणः नरेन्द्र मोदी नेतृत्वे क्रियमाणानां विकासकार्याणां जनकल्याणकारी योजनानां च उपरि जनविश्वासस्य मुद्रिका अस्ति। सः अवदत् यत् देशस्य जनतायाः पुनः एकवारं भाजपया नीतिषु सिद्धान्तेषु च विश्वासः प्रदर्शितः। तेन कार्यकर्तृभ्यः आह्वानं कृतं यत् तेनैव उत्साहेन संगठनम् अधिकं सुदृढं कुर्वन्तु तथा जनसेवायां निरन्तरं प्रवृत्ता भवन्तु। अस्मिन् अवसरे संतोष जायसवालः, निखिल कंडुलना, सुबोध गुप्तः, विनय गुप्तः, नीरज जायसवालः, नीरज पाढ़ी, पुरेंद्र माझी, कृष्ण भगतः, आलोक भगतः, राजू साह, रूपेश गुप्तः, कृपा सिंधु बेहरा इत्यादयः बहवः कार्यकर्तारः उपस्थिताः आसन्। ह्यः सायंकाले प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याः भाजपा मुख्यालयं गत्वा चतुर्षु राज्येषु एकस्मिन् केन्द्रशासित प्रदेशे च विधानसभा निर्वाचनस्य परिणामानन्तरं सः दलस्य कार्यकर्तॄन् सम्बोधितवान्। ईरान देशः संयुक्त राज्य अमेरिका देशाय होर्मुज जलसन्ध्यां न प्रविष्टुं सावधानम् अकरोत्। तेनोक्तं यत् अस्मिन् क्षेत्रे प्रवेशस्य कस्मिन्नपि प्रयासे बलप्रयोगः भविष्यति। एकस्मिन् वक्तव्ये ईरान देशस्य खतम अल अंबिया केन्द्रीय मुख्यालयः अवदत् यत् कापि विदेशीय सशस्त्र सेना मुख्यतया यूएस सैनिकाः यदि महत्वपूर्णे नौकायान मार्गे प्रविशन्ति तर्हि लक्षिताः भविष्यन्ति। ईरान देशस्य सेनया पुनः उक्तं यत् जलसन्ध्याः सुरक्षा ईरान देशस्य नियन्त्रणे एव अस्ति, तथा च नौकायानानां सुरक्षितमार्गाय तस्य सैन्येन सह समन्वयं करणीयम्। ह्यः जलमार्गे लम्बितानां नौकायानानां साहाय्यार्थं कार्यम् आरप्स्यते इति अमेरिका देशस्य घोषणायाः अनन्तरम् एषा पूर्वसूचना समागता अस्ति इति वार्ताः। धन्यवादाः।